कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपाल चूडामणि। ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः। श्रीभगवानुवाच ॐ अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् वं अहिंसा सत्यमक्रोधस्त्यागः सन्तिरपैशुनम् दया भूतेष्वललुप्त्वं मार्दवं हीरचापलम् वं तेजः क्षमा धृतिः शौच मद्रोहो नातिमानिता भवन्ति सम्पदं दैवीमभिजातस्य भारत वं दम्भोदर्पभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं वं दैवी सम्पद विमोक्षाय निबद्धायासुरीमता माशुचः सम्पदं दैवीमभिजातोऽसि पाण्डव वं द्वौ सर्गो लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरसः प्रोक्त आसुरं पार्थ मे शृणु वं प्रवृत्तिं च निवृत्तिं च जनान् विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते वं असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् वं एतं दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः वं काममाश्रित्य दुष्पूरं दम्भमानमदन्विताः मोहाद्गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः वं चिन्तामपरिमेयं च प्रलयन्तामुपश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः वं आशापाशशतैर्बद्धाः कामक्रोधपरायणाः इहन्ते कामभोगार्थ मन्यायेनार्थसञ्चयान् वं इदमद्य मया लब्धमिमं प्राप्स्ये मनोरथम् वं इदमस्तीदमपि मे भविष्यति पुनर्धनम् वं असौ मया हतः शत्रुर्हनिष्ये चापरान्नपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी वं आढ्यो हि जनवानस्मि कोऽन्योऽस्ति सदृशो मया जख्ये दास्यामि मोदिष्य इत्यज्ञानो विमोहिताः वं अनेकचिद्विभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च वं आत्मसम्भावितास्तब्धा धनमानमदन्विताः जजन्ते नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् वं अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः वं तानहं द्विषतः क्रूरा संसारेषु नराधमान् क्षिप्राम्यजस्रमशुभा नासूरीष्वेव जोनिषु वं आसूरीं जोनिमापन्ना मूढा जन्मनि जन्मनि माम प्राप्येव कौन्तेय ततो जन्त्यधमां गति वं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः
कामं क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् त्वं एतैर्विमुक्तः कौन्तेय तमद्वारे स्त्रिभिर्नरः आचरत्यात्मनः श्रेयो स्ततो जाति परंगति त्वं यः शस्त्रविधिमुत्सृज्य वर्तन्ते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परंगति त्वं तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि त्वं तस्दिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद विभागयोग नाम षोडशोऽध्यायः। श्रीकृष्णार्पणमस्तु।